Your spine straight, close your eyes, take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in, hold it there. Oh, oh. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणां नमो भगवते पुरुषाय तुभ्यं प्राणान् नमो भगवते पुरुषाय तुभ्यम्। ॐ हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्रीमहागणपतये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीहयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। उमाकोमलहस्ताब्जसम्भावितललाटकम् हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजं। वेट्रिवेल्मुरुगनक्क हर हरो हर। भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। स्वामी शरणमय्यप्पा कोमलङ्कूजनं वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। सायंकाले वनान्ते कुसुमितसमये सैकते चन्द्रिकायां त्रैलोक्याकर्षणाङ्गं सुरवरगणिका मोहनापाङ्गमूर्तिम् सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्यासहस्रैः वन्देऽहं रासकेलीरतमतिसुभगम् अस्य गोपालकृष्णम्। आनीलश्लक्ष्णकेशञ्ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दाद्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलम् चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्द। मोक्षाभिसारमय भागवताख्यदभ्यो नारायणीयनवनीतमहो गृहीत्वा मायामयौघपरितप्तजनाय योगात्
नारायणावनिसुराय नमोऽस्तु तस्मै। गंगा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्य यत्नान्यपि कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिदधुरुषयस्तेषु मां सज्जयेथाः। हरये नमः। गोपिका जीवनं स्मरणं गोविन्दा गोविन्द। श्री पोन्नुगुरुवायूरप्पने शरणं आनन्द चिन्मयने शरणं चोट्टानिकर भगवती अम्मये शरणं नारायण अखिल गुरो भगवं नमस्ते। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Narayaniam session. We have completed first 15 Dashakams. So we have to do a Parayanam of all 15. And the next time we'll do is at 20. And as we would progress, then we'll be dropping the previous Dashakams. So it's crucial to join these Parayan sessions because again, we may not be able to revisit them till we complete the whole text. So definitely, whenever we get Parayan time, sometimes we have missed a class and we don't know sometimes the tune. And this would be like something quick to catch up also. And those who have attended everything, for them to get the words on their tongue, so that it's not memorized, but it's fitted on their tongue very nicely. So even if your turn of chanting is not there, you would be chanting along. So practically everybody is going to chant today, all the 15 seconds, whether it's mute or unmute, it is immaterial. Okay. So without wasting time, let us go ahead. So first it's with the kids. Anika, today you are going to be alone or your brothers are going to join later? They are coming. Okay, fair enough. So everyone please raise their hands who want to chant and be a part of the Parayan. So that once I know how many are there, then it would be easy for me to distribute the verses. Please think and please do it right away. Later on, don't think and towards the end, raise the hands. So those who want to, please do it now so that the verse distribution becomes easy for me. That's it. 16. No more. Please think. All done? Okay. So let's begin to distribute. The first Dashakam. Of course, Anika, you would do the first Dashakam completely. Awesome. Love you. Second Dashaka. Arjun will do. Sorry. Anish would do the second Dashaka. And third Dashakam will give Arjun. Okay. So kids are taking the entire Dashakams. Fine. And is Prahlad there today? Lakshmi ji. Varsha ji, we are here, Hari Om, but Hari. we will chant on mute today. Okay, fair enough. So I thought it's a Parayan, so probably the first, fourth or fifth, the second, you both would be knowing. We know, but our practice is not on top, Varsha ji. So today we will chant on mute, Okay, but we okay, will chant the whole thing. okay, that's it. Okay, fine. So now is that about all the kids? Fine. So three Dashakams have gone. First to Anika, Anish second, and third one is to Arjun. Now we have 12 Dashakams. We have got 14. Okay. We will do something and we will have a repeat as well. We will give the whole Dashakams on it. It will be good. Pushpaji, go ahead with the fourth. Lata Balachandran ji, fifth Dashakam. Nikhila ji, you are alone or Shri Hari ji is there? I'm alone, Varsha ji. 4, 5. So for you, it will be 6.
Sahana ji 7, Lata Karthik ji 8, Padma Bhaskaran ji 9. I don't see. Lata Bhaskaran ji 9. Then Lakshmi, I think it would be Krishna Kumar Lakshmi. 10th, Padma R 11th, Sajeev ji 12th, Indra ji, you would do the full thing, right? 13th, Leela ji 14th, Geeta Murli 15th, and Hamsanandini, we will repeat the 15th Dashakam with you. So please everyone remember what you got. Varsha ji, sorry, I missed mine. Indra here. Sajeev ji, you were doing 12th, right? So a 13th one is for you. Thank you. Thank you, Varsha ji. So without any delay, over to you, sweetie. Anita, it's your turn to start. सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावदिव्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धेयदन्यत् तन्वा वाचादिया वा अजति भतजनः तथैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवन पुराधीशमेवाश्रयामः सत्वं यत्तत् पराभ्यामपरिकलनतो निर्मलं तेन भूतेन्द्रियैस्तेव पुरति श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदितपरसुखचिद्गर्भ निर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमति मधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलिसुभगत्तमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलंस्त्वा सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारण भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले यस्यासं शुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा तथासि स्वमहिमविभवा कण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावलि केलिकारं लावण्यस्यैकसारं सुकृतञ्जन दृशां पर्णपुण्यवतारं लक्ष्मी निषड्गलीलात् निलयनममृतस्यन्दस दोहमन्तः सिञ्चत्संचिन्तकानां पुरनुकल्लये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर
वखेदावः जीवभाजामुख्येवं पूर्वमालोचितमजितमयानिव मध्याभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वपुश्चिद्रसार्द्रं नेत्रैश्रोत्रैश्च पीत्वा परमसरसुधां रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानाभ्यर्थान्कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं शलभ्यो निरवधिकफलः पारिजातो हरे त्वं श्रुतं तं शक्रवाटी द्रुममभिलषति व्यर्थमध्रिव्रजोऽयम् कारुण्यात् काममन्यं तदति खलु परे स्वात्मदस्त्वं विशेषादैश्वर्याधीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्यास्त्वं चात्मा राम एवेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनयमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वाग्दागारवासिन्मुरहर भगवच्छब्दमुख्या शयोऽसि सूर्यस्पर्धि किरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् तद्रूपं वनमाल्यहारपटर श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयकितश्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहा काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीमालम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्य भुवनेन कस्य कुतुकं पुष्णाति विष्णु विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि
तेनास्याबत कष्टमच्युत विभो प्रेमस्थैर्यमयाद चापलबलाच्चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनास्तेष्वेषा वसते स्थिरैव दयितः प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वता सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्खोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाद्भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो तत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्मनिर्यन्मला बोधे भक्तिपथेऽथवा मायान्ति किं तावता क्लिष्टा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनश्चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मतरैः तद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यसिद्धिकरी जयत्यै विभो सैवस्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रतार्द्रुततरं वातालयाधीश्वर पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममूढहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति भत विष्णो कुरुदयाम् भवत्पादाम्बोजस्मरणरसिको नाम निवहानहं गायं कुहजन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव नहि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीश स्वैरं सतत परिनिर्भात परचित् सदानन्दा द्वैत प्रसपरिमग्नाः किमपरम्
भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेदशेष क्लेशौघन्न खलु हृदि सन्देहकणिका न चेद्यासस्योक्तिस्तव च वचनन्नैगमवचो भवेन्मिथ्या तथ्या पुरुषवचन प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनमथते पादतुलसी परिघ्राणे घ्राणौ श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभजलिते मामग्रहृदि त्वदीयं त्वद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसन् झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदिया दहन् तावद्देव प्रहित विविधार्थ प्रलपितः पुरः क्लृप्ते पादे वरद तव नेष्यामि दिवसा यथा शक्ति व्यक्तं नतिनुति निषेवा विरचयन् कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्या स्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रता उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परुचिता वारभेमहि चाधारणादिकम् इत्थमभ्यसन निर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजसुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धता सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोऽर्थमहरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव
तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिस्तत्रैकस्त्वमशिष्यथः किल परान् नन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारति मेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्या मना तिष्ठताम् नो चेत् किं गगनप्रसून सदृशां भूयो भवेत् सम्भवः एवं च त्विपरार्धकाल विगता वीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनै बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमिसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहिमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोभिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसाविति भवन् नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनस्तन्मात्रन् नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन्ततो मारुतम्
तस्माद्रूपमतो महोऽथ चरसन् तोयं च गन्धं महीम् एवं माधव पूर्वकलना दाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथङ् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तन् वान्यमून्या विशंश्चेष्टा शक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत् खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहै निःशेष जीवात्मको निर्भातो सिमरुत्पुराधिपसमान् त्रायस्व सर्वामयात् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिर्वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु हालौ शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भवनद्धररोत्थरोष्ठौ तारागणाश्च लोभत्रपे च भवनद्धरोत्थरोष्ठौ तारागणाश्च दशनाशमनश्च दंष्ट्रा मायाविलाससहितं श्वसितं स्म समीरो जिह्वाजलम् मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शुकन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निर्देवा भुजास्तनयुगन्तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्तु दांशुरव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषिणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुचारुर्युग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यौ महासुरगणोऽस्थिकुलानि शैलाः नाड्यत्सरित्समुदयस्तव
नाट्यसरित्समुदयस्तरवश्च रोमजीवादिजीयादिदं वपुरनिर्विशनीयमीश ईदृञ्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनस्तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यंशं सन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्त हृदय सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयन् चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यदीक्षितवता वाक्यार्थमुत्पश्यताम् दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदा तत्विशो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनास्तत्ते धाम निरस्तसर्पशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तराम् त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाढ्या कल्पदीप्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणं विश्वेषां तव रूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्द प्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा संभृत संभ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्ट तन्त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिस्थिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं
सृष्टौ तं समुदैरयस्त भगवन्नुल्लासयोलाघताम् एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्ध जन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समौ स्वसृष्टैर्नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनौ स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्वयवोर्धरूपमेकं परार्दत् पञ्चाशदब्दमधुना स्वयवोर्धरूपमेकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरौ समीयुस्तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रबुद्धा प्रबोध कालाख्यशक्तिप्रथमप्रबुद्धा प्राबोधयत्वाङ्खिल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुह कुड्मलन्ते कलेबरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णु तस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदं बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशं वृत्ताननश्चतुर्वदन तामगाद्रिकसदृष्टदृष्ट्यम्बुजाम् महार्णवविधूर्णितं कमलमेव तत्केवलम्
विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् स एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्त्विदम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेदिति स्म कृतनिश्चयः खलु नालन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधी त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् गयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोलसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यतश्च परितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत् कटकहारकेयूरयुक्त मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजह्ने दर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषिदिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्तितस्वगुणबौहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाण बदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटे उदीर्य गिरमादधा मुदितचेतसंवेधसम् शतं कृततपास्ततस्त खलु दिव्य संवत्सरान्नवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कंपितं पयसि पंकजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवृत्ते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः वैकुण्ठवर्धित बलोत्थ भवत्प्रसादादम्बोजयोनिसृजत् किल जीवदेहान् स्थास्नूनि भूरहमयानि तथा तिरश्चान् जातिं मनुष्यनिवहानपि देवभेदान् मृत्यागृहास्मि मतिरागविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधा ससृष्ट्वा उद्धात्मतामस पदार्थविधानदूनस्तेने त्वदीयचरणस्मरणौ विशुद्धै तावत् ससृज मनसा सनकं सनन्दं भूय सनातनुमुनि च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमाना त्वत्पादभक्तिरसिका जगृहुर्नवानि तावत् प्रकोपमुदितं प्रतिरुन्ध्रतोऽस्य भ्रूमध्योद्भ्रूम
द्योतो जनिमृडो भव देकदेशः नामानि मे कुरु पदानि चहाविरिञ्चे त्यादोरुरोध किल तेन स रुद्रनामा एकादशावयः वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय तसादरन्त्वम् रुद्राभिसृष्ट भयदाकृति रुद्रसङ्गं सम्पूर्यमाण भुवनत्रय सम्पूर्यमाण भुवनत्रय भीतचेताः मा प्रजासृज तपश्चर मङ्गलायेत्यचष्टतं कमलभूर्भुव धीरितात्मा तस्यात् सर्गरसिकस्य मरीचिरित्रिस्तत्राङ्गिराकृतमुनिः पुलयः पुलस्त्यः अङ्गादजायत भृगश्च वसिष्ठदक्षो श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजनत्कधर्म च वाणी विधाय विधिरङ्ग च सङ्कुलोऽभूत् त्वद्बोधितैः सकनदक्ष मुखैस्तनूजै रुद्राबोधितश्च विरामतमो विमुच्यन् वेदान् पुराणि निवहानपि सर्वविद्याः कुर्वन् निजानन गणाश्चतुरानुनोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्रानुवंस्तव पादाम्बुजमाश्रितोऽभूत् जानानुपायमत देहमचो विभज्य स्त्रीपौंसभावमभज जन्मनुतधूभ्यां ताभ्यां च मनुष्यकुलानि विवर्धयंस्ताम् गोविन्दमारुतपुरेषु निरुक्तिरोगान् क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैरनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् द्वास्थौ जयास्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरांसार्पितचारुबाहुरानन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्धान् निजवासनान्धौ
तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजासृजति मय्यवनिर्निमग्ना स्थानौ सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभू रम्भोरुहाक्ष तव पादयुगं व्यचिन्तेत् हा हा विभो जलमहन्यपिबं पुरस्तादद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अङ्गुष्ठमात्रवपुरपतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समृजम्भतास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्तमुच्चैर्विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुमुलनाः परिनद्य भूयस्तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखद्घोरघोणः तूर्णप्रदीनजलदः प्रदिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवथेरिथत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमङ्गलकुलङ्कुलकलशोर्मिमालम् आविश्य भीषणरवेण रसातलस्थानाकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकानविगनय्यसुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधासलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोरसलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् हिरण्याक्षन्तावत् वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुद्धीतारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावि विष्णोर्हरति भवदीयो वसुमतीं प्रभो कष्टं किमिदमिति तेन बिगदितः नादन् क्वासौ क्वासा वितिसमुनिना दर्शितपतः भवन्तं सम्प्रापत्
धरनिधरमुद्यान्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं दुरुक्तैर्विद्यान्तन् दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चिकितं स्वेव नमहसा पयोदावादाय प्रसभमुदयुक्ता मृदविधौ गडापानौ दैत्ये त्वमपि हि गृहीतोन्नतगदौ नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौ सुख्यान् मिलति सुरसङ्गे द्रुतममुन् निरुन्ध्या सन्ध्या तः प्रथममिति दात्रा जगदिशे गदोन्माद्रे तस्युंस् तव खलु गदयां दितिभुवो गदा गताद् भूमौ जतिति पतितायामहह भोः मृदुस्मेरास्यस्त्वन् तनुजकुलनिर्मूलनाचनं महाचक्रं स्मृत्वा करभुवि ददनोरुचिषे ततः शूलन् काल प्रतिमऋषि दैत्ये विसर्जति तैश्चिन्तनेन करकलित चक्र प्रहरणात् समारुष्टो मुष्ट्या सकलु वितुदंस्त्वं समतनोत् गलन् माये मायस् त्वयि किल जगन्मोहनकरीः भवच्चक्र ज्योतिष कनलवनिपातेन विदुते ततो माया चक्रे वितत गणरोषान्धमनसं गरिष्ठाभिर्मुष्टि विघ्रन्तमसुरं स्वपादेन गुस्तेन श्रवणपदमूले निरवधिः महाकाय सोयन् तव चरणपाद प्रमथितः गलद्रक्तो वक्त्रात् अपतदृशिभिः श्लाघितहतिः तदा त्वामुद्धाम प्रमदभर विद्योति हृदया मुनीन्द्र संद्राभिस् स्तुतिभिरनुवन्नद् वरदनुम् त्वचि चन्दो रोमस् स्वपि कुशगणश्चक्षुषि घृतां चतुर्होतारोग्रौ सृगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुष कर्णे च चमसः विभो सोमो वीर्यं वरद गलदेशेऽप्युपसदः मुनीन्द्रैरत्यादस् स्तवन मुखरेर्मिद मोदितमनः महीयस्या मूर्त्या विमलतर कीर्त्या च विलसन् स्वदिष्ण्यौ सम्प्राप्तः सुकर सविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते समनुस्मृततावकाङ्घ्रियुग्मं समनुः पङ्कज is for me, na? Start quickly, please.
Samanus, why it is getting muted? Not getting muted. Please start. Don't make so much confusions. Samanusmrita Savagankhriyukmam. Can you hear? Samanupangaja Sambhavanga Janma Nijamandara Mandaraya Keenam Charidante Kathayan Sukhanninaya Samaye Khalu Tatra Kardamakyo Druhinachaya Bhavastatiya Vacha Tritasarga Rasomi Sargaramyam Bhagavan Swamayutam Samasisheve Garudopari Kalamekha Kamram Vilasatkeli Saroja Pani Patmam Hasito Lasitananau Vipotvam Vapura Vishpurushesma Kardamaya Sada Sarvatra Govinda Nama Sankirtanam Govinda Govinda Suvate Pulakavrtaya Tasmai Manuputri Daitanavavi Putrihi Kabilanja Sutau Swameva Paschat Swagadinchapyanagrihy Durgatopi Samanushata Rupaya Mahishya Gunavatya Sutaya Cha Devahutya Bhavatirita Naratopatishtaha Samagat Kardamamagati Pratiksham Mananopahrudancha Devahutim Taruniratnamavapya Kardamosau Bhavadarchana Nirvrutopi Tasyam Trithashishrushanaया Dathau Prasadam Sapunastvatupasana Prabhavat Dayita Kama Krute Krute Vimane Vanita Kula Sankulo Navatma Vyaharat Deva Patheshu Devahutya Sadavarshamath Vyatitya Soyam Navakanya Samavapya Dhanya Rupaha Vanayana Samutyatopi Kanda Hidakritva Jananarsuko Nyavalsit Nijabartragira Bhavannivesh Nijabartragira Bhavannisheva Niratayama Madhav Deva Devahutya Kabilastwamajayatha Janana Prathayishyan Paramatma Tattva Vidya Sada Sarvatra Govinda Nama Sankirtanam Govinda Govinda Vaname Yushi Kardame Prasanne Mata Sarvaswamupadishan Jananyai Kapilatmaka Vayu Mandiresha Turidantam Paripahi Mangadaukat Mitiriha guna sakta bandha kritteshva matiriha guna sakta bandha kriteshva sakta vamrita krita puranthe bhakti yogastu saktim mahadanu kamalam abhya bhakti revatra sadhya matiriha guna sakta bandha Matiriha guna sakta bandha kritesh. Sorry, ma'am. One more. Bandha kriteshva sakta tvamamrita kriduparundhe bhakti yogastu satim mahadanugamalabhya bhaktirevatra sadhya kapilatanurititvam devahutyai nyagadihi.
प्रकृति महदहंकाराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वन् देवहूत्यैन्यगादिः प्रकृतिगत गुणौगैर्नाज्यते नाज्यते पुरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैरसाप्ये मदनुभजन तत्त्वालोचनैस्याप्यपेयात् कपिलतनुरिति त्वन् देवहूत्यैनगादिः मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालौ शीलयेतानुवेलं कपिलतनुरिति त्वन् देवहूत्यैनगादिः मम गुणगणालीला कर्णनैकीर्तनाद्यैर्महिसुरसरिद्रोग प्रख्य चित्तानुवृत्तिः भवति परम भक्ति साहि मृत्यो विचेत्री कपिलतनुरिति त्वन् देवहूत्यैनगादिः अहह बहुलहिंसा सञ्चितार्थ कुष्टम् बहुलहिंसा सञ्चितार्थ कुटुम्बं प्रतिदिनमनुपुष्णान् स्त्रीजितो बाललाली विशतिः ग्रहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वन् देवहूत्यैनगादिः युवति झठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयो लङ्घ्य बाल्यं पुनरपि मदत्मुख्ये ये मुख्यान् एव तारुण्यकाले कपिलतनुरिति त्वन् देवहूत्यैनगादिः पितुर्सुरगणायाजी धार्मिको यो ग्रहस्थः स च निपतिति काले दक्षिणाधोपगामी मयि निहितमकामं कर्मदूतकृपार्थं कपिलतनुरिति त्वन् देवहूत्यैनगादिः इति सुविदित देयान् देवहे देव इति सुविदित वेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वङ्गतो योगी संघैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनिहितार्थं वर्तसे प्रागुदिश्चाम् परम किमु बहुत्या त्वत्पदाम्भोज भक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वन् तद्विधूयामयान्मे गुरुपवनपुरे दे त्वय्युपाधस्त्वभक्तिम् मदिरिगुणसक्ता बन्धकृते स्वसक्ता मुदकृदुपरुन्धे भक्ति
योगास्तु शक्तिं महदनुगमलभ्य भक्तिरेवात्र ताध्या कपिलतनुर्दित्वन् देवहूद्यै नगादीः प्रकृतिमहदङ्काराश्च मात्राश्च भूत्यान् यपि कृतदाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुर्दित्वन् देवहूत्यै न्यगादि प्रकृतिगणगुणौघैर्नाज्यते पूरुषोऽयं यति तु सजति तस्यां तद्गुणास्त्वं भजेरन् मदनुभजत तत्त्वालोचनैशाप्यपेयात् कपिलतनुर्दित्वन् देवहूत्यै न्यगादीः विमलमतिरूपात्यैराचनाद्यैर्मदङ्गम् गरुडसमाधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलत्यतमां रुचितुलितमानं शीलयेतानुवेलं शीलयेतानुवेदम् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैर्मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठर खिम्ना जातबोधोऽप्यकाण्डे प्रसव गलित बोध पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तूदक्पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोज भक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्दा नारायणा अखिल गुरो भगवन् नमस्ते. Hari Om everyone. So we thought we wouldn't complete Battle's Grace. We have completed. But I think from Leela ji's turn, everything is topsy-turvy and confusions. So we are not yet ready. The last and all, like
towards the last 3. So we'll have to definitely practice a lot, but that doesn't mean the first 12, 13 people were okay. In total, only 2 people were okay. Rest all were not yet ready. So this is what I'm saying with Narayaniam. Daily practice is needed. So the chanting was not up to the mark, even with many of the old chanters as well. Only 2 people have chanted good, but nevertheless, it was our first 15 dashakams at a stretch. We've done it. We've taken little extra time. We've taken borrowed time from the daily Gita as well. First, the pronunciations have to fit on the tongue. Then only I can talk about the speed. So nobody got any message or that you should chant fast. So we were extremely slow. We need to build up the speed. But to build up the speed, the words should fit on our tongue. So when we open the dashakam, we should be able to look and chant at it at least. So that much practice is needed. So I must say that barring 2 of you, none of you have practiced. So I won't mention whose name and all, but it's like practically all of you are not chanting it every day or practicing it regularly. That is the proof that I have got now. So please, when we now complete the 20th dashakam, we will have all this done again. So keep yourself at your daily pace. 1 dashakam, 2 dashakam, something you hold on to, and something which is very difficult, where the tongue has to twist or where the breath has to be controlled. Yes. And sorry, Hamsanandini ji, I had to take your turn because the mistakes were too much. Means the word itself is changing, so I had to take it over. So I'm very sorry about it, but it's okay. We know what we have to do. And one person probably has practiced very nicely and trying very hard to reach is Indraji, who, of course, there is a limitation of her pronunciations with the Alpaprana, Mahaprana. But the tune and the method and that was going on was so nice. So Indraji, excellent. You are practicing and taking a lot of effort. It is shown through your chanting. So one definite applause for you for doing that. It shows you are chanting. But some of you have never opened the books at all. And some of you who know to chant very well have taken it for granted that yes, they can pull it out without practice. But no, it doesn't happen with Narayaniam. Good. We have done our first 15 session. Next, we look forward for the 20th. We will come with more practice and more zeal. And this was probably an eye-opener. And we should keep up the speed as well. And it's possible to do it in an hour, even 20 dashakams. So that is the speed that's needed. But I'll not insist on the speed at the moment. I'll insist on pronunciations at the moment. If that is fitting, then the speed will come automatically. So congratulations, all of you, to have done this. Next week onwards, we'll go straight into the 16th Dashaka itself. Okay. Let's end our session and get into the daily Gita. Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Om, everyone. See you all next week. Hari Om. Thank you. Thank you, Ushaji. Thank you, Varshaji. Hari Om. Thank you. Thank you, Varshaji. Thank you, Varshaji. Hari Om. Thank you, Varshaji. Hari Om. Thank you very much. Thank you. Hari.